येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रबलं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। मुनित्रयं नमस्कृत्य तदुक्तेः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। अग्रे कात् किं नन्दन प्रत्ययस्थात् कात् पूर्वस्यात इदाप्यसुपः इति सूत्रे विद्यमानानां दलानां प्रयोजनम् उच्यते। कात् किं प्रत्ययस्थात् कात् इति इत्यत्र कात् इति नास्ति। सूत्रस्वरूपं किं भवति? प्रत्ययस्थात् पूर्वस्य अतः इदाप्यसुपः। प्रत्ययस्थात् ककारात् इति नास्ति। प्रत्ययस्थात् पूर्वस्य अकारस्य इकारः स्यात् आपि परे स आप सुपः परो न चेत् इति सूत्रार्थः फलति। कुत्र दोषः? नन्दन टु नदी समृद्धौ इति कश्चन धातुः। टु नदी समृद्धौ तस्मात् नन्दिग्रहिपचादिभ्यो ल्युणिन्यचः इति एकं सूत्रमस्ति। तेन ल्यु इति प्रत्ययः नदी टु नदी धातु अयम् इदित् इत् यस्य सः इदित् अतः इदितो नुम् धातोः इत्यनेन नुमागमः धातुः। मित्वात् नद् नकारोत्तरवर्ति अकारः अन्त्यः अच् तस्मात् परे भवति नुम् खलु न नद् इति जातः। नकारस्य नश्चापदान्तस्य झलि इत्यनेन अनुस्वारः अनुस्वारस्य परसवर्णः इत्यनेन परसवर्णः नन्द ल्यु इति वर्तते। युवोरनाकौ इत्यनेन अन इति आदेशः ज्ञायते। नन्द अन नन्दन इति जातः। इदानीं स्त्रीत्वविवक्षायाम् अजाद्यतष्टाप् नन्दन इति रूपं साधितम्। अत्र आशंका प्रत्ययस्थात् अस्ति प्रत्ययः ल्यु नाम तस्य स्थाने अन इति आदेशः कृतः। प्रत्ययस्थात् पूर्वस्य अकारस्य पूर्वः अकारः नन्दन इत्यत्र नकारोत्तरवर्ति अकारः खलु। प्रत्ययस्थात् पूर्वस्य अथवा प्रत्ययात् पूर्वस्य अकारस्य इकारः स्यात्। अकारस्य इकारः स्यात् आपि परे आप परे अस्ति सः आप सुपः परः नास्ति खलु। अतः अत्र प्राप्नोति। अतः किं वक्तव्यं? कात् इति वक्तव्यं। कात् इति उच्यते चेत् प्रत्ययस्थात् ककारात् पूर्वस्य अकारस्य इकारः। अत्र प्रत्यये ककारः नास्ति। ल्यु इति प्रत्ययः तस्य अन इति आदेशः अक इति आदेशः न अन इति आदेशः अतः इत्थं न भवति नन्दन इत्येव ज्ञायते। अग्रे पूर्वस्य किं परस्य मा भूत्। प्रत्ययस्थात् इति सूत्रे पूर्वस्य इति अस्ति। प्रत्ययस्थात् कात् पूर्वस्यातः इति अस्ति खलु। पूर्वस्य इति अस्ति। प्रत्ययस्थात् कात् अतः इदाप्यसुपः कः अर्थः? प्रत्ययस्थात् ककारात् ककारात् अतः अकारस्य इकारः स्यात् आपि परे स आप सुपः परो न चेत् इति। कुत्र दोषः? कटुका कटुका इत्यत्र दोषः। कटु कटुका इति अस्ति प्रातिपदिकं कटुका। इदानीं कटु इत्यस्मात् क इति प्रत्ययः स्वार्थे कटु इत्यस्य यः अर्थः स एव अर्थः प्रत्यये सत्यपि। कटु इत्यस्मात् क इदानीं किं भवति? टाप् भवति अजाद्यतष्टाप् कटुक आ इति अस्ति। इदानीं पश्यतु प्रत्ययस्थात् ककारात्
अस्ति खलु प्रत्ययस्थात् ककारात् पूर्वस्य इति नास्ति प्रत्ययस्थात् ककारात् पूर्वस्य वा परस्य इति नास्ति प्रत्ययस्थात् ककारात् अतः इकारः स्यात् कटुक इत्यत्र कटु इत्यत्रापि एकः ककारः वर्तते प्रत्ययस्थात् ककारात् ककारेपि अस्ति पूर्वककारेपि अस्ति उत्तरककारेपि अस्ति क इति प्रत्ययः खलु कटुक प्रत्ययस्थात् ककारात् पूर्वस्य इति नास्ति प्रत्ययस्थात् ककारात् अतः अकारस्य इकारः स्यात् आपि परे सः आप सुपः परो न चेत् आप परगत्वम् अस्ति आपि परे किं क इत्यस्य इत्वं प्राप्नोति खलु पूर्वस्य किं परस्य मा भू परस्य ककारस्य इदानीं प्राप्तिः अस्ति अस्तु कटुक इति अस्ति खलु तस्य अकारस्य प्राप्तिः प्रत्ययस्थात् ककारात् प्रत्ययस्थस्य अकारस्य प्रत्ययस्थात् ककारात् अकः अतः इकारः स्यात् अकारस्य इकारः स्यात् आपि परे आपस्ति परे अतः पूर्वस्य इति वक्तव्यं पूर्वस्य इति उच्यते चेत् किं भवति प्रत्ययस्थात् ककारात् पूर्वस्य अकारस्य पूर्वः अकारः नास्ति उकारः वर्तते अतः किम् अत्र इत्वं न भवति सवर्णदीर्घे कटुका अग्रे अत इति तपरः किं राका प्रत्ययस्थात् कात् पूर्वस्यातः इत्यत्र पूर्वस्य अतः इति वर्तते अतः इति तपरकरणम् अस्ति पूर्वस्या अथवा अतः इति षष्ठी खलु पूर्वस्यास्य कः अर्थः प्रत्ययस्थात् ककारात् पूर्वस्य अस्य नाम अकारस्य इत्यर्थः अस्य इकारः स्यात् आपि परे स आप सुपः परो न चेत् इति सूत्रार्थः ज्ञायते इदानीं पश्यतु किं भवति रादाने इति कश्चन धातुः तस्मात् नुल् प्रत्ययः अक इति आदेशः राक इति जातः तस्मात् टाप् राक आ किं कर्तव्यं पश्यतु प्रत्ययस्थात् अस्ति खलु प्रत्ययः नुल् का प्रत्ययस्थात् ककारात् पूर्वस्य अस्य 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 आ इत्यनेन इदानीम् अष्टादशानां ग्रहणं कर्तव्यम् अष्टादश वर्णेषु आकारोऽपि वर्तते अतः तस्यापि इदानीम् इत्थं स्यात् तन्मा भवतु इत्येतदर्थं किं कृतम् अतः इति तपरकरणं कृतं तपरकरणात् अत्र रा इति आकारः अस्ति खलु इत्थं न भवति राका इत्येव टाबे टापि सवर्णदीर्घे राका अत इति तपरः किं राका अग्रे आपि किं कारकः किं प्रत्ययस्थात् कात् पूर्वस्यात पूर्वस्य आतः इति नास्ति इदानीं किमस्ति प्रत्ययस्थात् कात् पूर्वस्य प्रत्ययस्थात् कात् पूर्वस्य पूर्वस्यातः इत असुपः आपि इति नास्ति सूत्रार्थः कः भवति प्रत्ययस्थात् ककारात् पूर्वस्य अकारस्य इकारः स्यात् परे सुप् नास्ति चेत् कुत्र दोषः कारकः डुक्रीकरणे इति धातुः वर्तते तस्मात् कः प्रत्ययः नुल् त्रचौ इति सूत्रेण नुल् प्रत्ययः कृ नुल् आदि अचोञ्यणिति इति वृद्धिः कार् नुल् योर नाकु
कार अक कारक कारक इत्यवस्थायामेव पश्यतु प्रत्ययस्थात् ककारात् पूर्वस्य रेपोत्रवर्ति अकारस्य इकारः स्यात् आपि परे इति नास्ति परे सुप् नास्ति चेत् परे सुप् नास्ति खलु कारक इति अस्माभिः इदानीं निष्पादितं रूपं परे सुप् नास्ति अतः अत्र इत्थं प्राप्नोति अतः किं वक्तव्यम् आपि इति वक्तव्यम् आपि इति उच्यते चेत् नाम स्त्रीत्वविवक्षायाम् आपि कृते स्त्रीत्वविवक्षायाम् एव आप् भवति इदानीं कारक इति प्रातिपदिकस्य स्त्रीत्वविवक्षायाम् अजाद्यतष्टाप् इत्यनेन टाप् प्रत्ययः विधीयते कृतः इदानीं पश्यतु प्रत्ययस्थात् ककारात् पूर्वस्य अकारस्य इकारः स्यात् आपि परे अस्ति खलु आप् सः आप् सुपः परे नास्ति कारिका इति भवति साधितं इदानीम् अत्र सुप् नास्ति खलु आप् नास्ति खलु अतः इत्थं न भवति इदानीं सुप्रत्ययः विधीयते विशिष्टात् प्रातिपदिकसंज्ञायां ऋत्वविसर्गे कारकः ज्ञायते अग्रे मामकनरकयोः उपसंख्यानम् किमर्थं वार्तिकम् आरब्धं सूत्रेण प्राप्तिः नास्ति अतः वार्तिकम् आरब्धम् इति तु सुलभतया वक्तुं शक्नुमः खलु सूत्रेणैव सिद्ध्यति चेत् किमर्थं वार्तिकम् अतः आदौ मामक इति रूपं कथं सिद्ध्यति इति द्रष्टव्यं मम इयम् इति विग्रहे मम इयम् इति विग्रहे युष्मदस्मदोरन्यतरस्यां खञ् च इति एकं सूत्रमस्ति अवगतं युष्मद् अस्मद् शब्दस्य मम इयं इयं पाठशाला मम अतः मामिका एषा अवगतम् इयं पाठशाला मम अतः अस्मद् इति शब्दात् युष्मदस्मद् शब्दः अस्ति खलु अस्मद् शब्दात् युष्मदस्मदोरन्यतरस्यां खञ् च इति एकं सूत्रमस्ति तेन अण् इति प्रत्ययः अस्मद् अण् इति अस्ति अस्मद् अण् इति अस्ति किं कर्तव्यम् अस्मद् अण् इति स्थिते तवकममकाव् एकवचने इति एकं सूत्रमस्ति अवगतं मम इयं खलु इति मम इति एकवचनमस्ति तवकममकाव् एकवचने एकवचने विवक्षिते अस्मद् शब्दस्य मम का इति आदेशः युष्मद् शब्दस्य तव का इति आदेशः अत्र अस्मद् शब्दः अस्ति अतः मम का इति आदेशः मम का अण् खलु मम का अ इति अस्ति अण् नित् अयं तद्धितप्रत्ययः अतः आदिवृद्धिः भवति विधायकं सूत्रं किम् समासप्रकरणे पूर्वस्यां शालायां भवः इत्यत्र तत् सूत्रमागतमासीत् तद्धिते श्वचामादेः निति निति च प्रत्यये परे तद्धितेषु तद्धिते निति निति च प्रत्यये परे अचामादे रचो वृद्धिः स्यात् खलु इति किं मम का इत्यत्र आदिः अच्चकः अस्ति मकारोत्तरवर्ति अकारः तत्र वृद्धिः मामक अवगतं मामक अपसंज्ञायस्य च मामक स्त्रीत्वविवक्षायां टाप् इदानीम् अत्र प्रत्ययस्थात् कात् पूर्वस्यात् इति सूत्रेण इत्थं न प्राप्नोति कुतः अयं प्रत्ययस्थः नास्ति तर्हि कः अयम् आदेशः खलु अस्मत् शब्दस्य मम किं मम का इति आदेशः कृतः अयम् आदेशः
अतः पूर्वसूत्रेण अप्राप्ते किं वार्तिकमारब्धं मामकनरकयोरुपसङ्ख्यानम् मामकनरकयोः ककारात् पूर्वस्य अकारस्य इत्त्वं भवति इति वक्तव्यम् मामका इति अस्ति खलु ककारात् पूर्वस्य अकारस्य इत्त्वे मामिका इति रूपं मामिका एवमेव नरिका नरिका नरान् काति नरान् कायति कै गई शब्दे कायति नर जस् कै आतोनुपसर्गे कः उपपदमतिङ् इत्यनेन समासः नरान् नर आम् कै क इति अलौकिकविग्रहवाक्यम् उपपदमतिङ् इति सूत्रेण समासः सुपो धातु प्रातिपदिकयोः इत्यनेन सुपः लुक् किं भवति आदे च उपदेशे अशित् इति आत्वं भवति एतत् सर्वम् अधीतं लघुसिद्धान्तकौमुद्यां किं जातं नर का क क इति अयं प्रत्ययः अतः लशक्व तद्धिते इति एकं सूत्रमस्ति तेन ककारस्य संज्ञा अ इति अवशिष्यते नर का अ आतो लोप इति च इति एकं सूत्रं तेन आकारस्य लोपः गोदः इति उदाहरणम् आगतमासीत् तत्र अस्तु किं जातं नर क अ नरका स्त्रीत्वविवक्षायाम् अजादितष्टा नरक आ खलु इदानीं प्रत्ययस्थात् इति वक्तुं न शक्यते कुतः अयं ककारः अयं ककारः आदेशः न पूर्वस्मिन् रूपे आदेशरूपः आसीत् मामक इति अयं धातुः अत एव पूर्वमुक्तं कैगै शब्दे इति धातोः आतोनुपसर्गे कः इत्यनेन क प्रत्ययः इति ज्ञायते अतः न प्राप्तम् इत्त्वं न प्राप्तम् अतः मामकनरकयोरुपसङ्ख्यानम् इति इत्त्वम् आरब्धम् इदानीं किं भवति इत्त्वे नरका नरिका नरिका इति रूपं सिद्ध्यति अग्रे त्यक्त्यपोश्च त्यक्त्यपोः च त्यक् त्यप् एतदन्तयोः परयोः अकारस्य इकारः स्यात् स्त्रियम् आपिपरे स अप् सुपः परो न चेत् पूर्वसूत्रात् अतः इत् इति अनुवर्तते असुत् इति अनुवर्तते आपि इत्यपि अनुवर्तते ज्ञायते दाक्षिणात्यिका खलु दाक्षिणात्यिका कथं दाक्षिणात्यिका दक्षिणस्यां दिशि अदूरे भारतस्य दक्षिणभागे वयं वसामः खलु अतः मध्यप्रदेशे स्थित्वा वक्तव्यम् इदानीं वाक्यं किमिति दक्षिणस्याम् अदूरे दक्षिणस्यां दिशि अदूरे नाम दक्षिणस्यां दिशि समीपे सन्ति ते के बेङ्गलूरुजनाः अस्मदपेक्षे खलु मध्यप्रदेशे स्थित्वा वक्तव्यं तदानीं शृङ्गेरी अन्ते भवति बेङ्गलूरु शृङ्गेरी अपेक्षया पूर्वं मध्यप्रदेशात् पूर्वं ज्ञायते खलु किं जातं दक्षिणस्यां दिशि अदूरे समीपे दक्षिण इति प्रातिपदिकात् दक्षिणादाच् इति एकं सूत्रमस्ति तेन आच् इति प्रत्ययः दक्षिणशब्दात् दक्षिण आ अयमजादिः खलु अतः पूर्वस्य भसंज्ञा यस्येति च इति दक्षिण इति नकारोत्तरवर्ति अकारस्य लोपः
दक्षिण आ दक्षिणा इति जातम्। इदानीं दक्षिणा इति अयं शब्दः तद्धिते श्वचामादेः तद्धितश्च सर्वविभक्तिः इति एकं सूत्रमस्ति। यस्मात् सर्वा विभक्तिः नोत्पद्यते सः तद्धितान्तः अव्ययसंज्ञं स्यात् इति तस्य सूत्रस्य अर्थः। अवगम्यते वा? यस्मात् किं तद्धितश्च सर्वविभक्तिः यस्मात् प्रातिपदिकात् सर्वाः विभक्तयः नोत्पद्यन्ते सोजसमोट् नोत्पद्यन्ते तत्तद्धितान्तः अव्ययसंज्ञकः भवति। तत्परिगणनं कर्तव्यम् इति तत्र उक्तम्। अव्ययप्रकरणे अस्ति इदं सूत्रं। पाठ्यक्रमे आसीत्, अस्माभिः तु न अधीतं। किं जातं? परिगणनं कर्तव्यं। तत्र आच् इति अस्ति। आच् इति तद्धितः किमपि नास्ति, अतीव सुलभमस्ति। आच् इति अयं तद्धितप्रत्ययः तादृशतद्धितप्रत्ययान्तस्य अव्ययमिति संज्ञा भवति। अव्ययमिति संज्ञा भवति। दक्षिणा इति इदानीम् अव्ययम्। दक्षिणस्यां दिशि अदूरे खलु विग्रहः। एवं विग्रहे दक्षिणा इति प्रातिपदिकात् दक्षिणादाच् इत्यनेन आच् प्रत्ययः उपसंज्ञा यस्येति च दक्षिणा इति जातम्। इदानीम् अयं दक्षिणा इति शब्दः अव्ययशब्दः भवति। कुतः? आच् प्रत्ययान्तस्य अव्ययसंज्ञा विहिता वर्तते शास्त्रे। अवगतं? केन सूत्रेण? तद्धितश्च सर्वविभक्तिः इति सूत्रेण अव्ययसंज्ञा अस्ति। अस्माकं कृते तदपेक्षितम्। अवगतं? तदनन्तरं दक्षिणा पश्चात् पुरसस्त्यक् इति एकं सूत्रमस्ति। अवगतं? दक्षिणा भवा नाम दक्षिणस्यां दिशि अदूरे भवा इत्यस्मिन् अर्थे भव इत्युक्ते इरुविके इत्यर्थः। ದಕ್ಷಿಣದ ದಿಕ್ಕಿನಲ್ಲಿ ಸಮೀಪದಲ್ಲಿ ಇರುವಳು ಯಾವಳೋ ಅವಳು. ದಕ್ಷಿಣ ಇತ್ಯಸ್ಮಾತ್ ದಕ್ಷಿಣಾ ಪಶ್ಚಾತ್ ಪುರಸಸ್ತ್ಯಕ್ इति सूत्रेण चक् इति प्रत्ययः। त्यक् त्य इति अवशिष्यते। दक्षिणा त्य इति जातं। त्यक् कित् खलु, अतः किति च इति एकं सूत्रमस्ति। नित् अस्ति चेत् तद्धितेषु च मादः इत्यनेन आद्यचः वृद्धिः। यदि प्रत्यये कित्वमस्ति तदानीं किति च इति सूत्रेण आद्यचः वृद्धिः। दक्षिणा त्य इत्यत्र कित्वमस्ति, अतः दक्षिणा इति शब्दे यः आदिः अच् वर्तते कः वर्तते? दकारोत्तरवर्ति अकारः वर्तते। अतः तस्य वृद्धिः का भवति? दाक्षिणात्य खलु, दाक्षिणात्य इति जातम्। इदानीम् अजाद्यतष्टाप् इत्यनेन टाप् प्रत्ययः खलु, अदन्तमस्ति। दाक्षिणात्य इति स्त्रीत्वविवक्षायां पूर्वमुक्तं। दक्षिणस्यां दिशि अदूरे भवा या सा स्त्री इति दाक्षिणात्या सा। इदानीं दाक्षिणात्या एव दाक्षिणात्यिका, दाक्षिणात्या एव इति विग्रहे दाक्षिणात्या इति शब्दस्य यः अर्थः स एव अर्थः स्वार्थः। स्वार्थे क इति प्रत्ययः। स्वार्थः नाम स्वप्रकृतेः यः अर्थः स एव अर्थः स्वार्थः। स्वार्थे क इति प्रत्ययः। क प्रत्ययस्य अर्थः नास्ति। इदानीं किं त्यक् इति प्रत्ययः कृतः पूर्वं। त्यक् इति प्रत्ययस्य कश्चन अर्थः वर्तते। कः अर्थः? भवरूपः अर्थः खलु। करोति इति कर्ता,
त्रच्च प्रत्ययः तस्य प्रत्ययस्य कश्चन अर्थः वर्तते कः कर्तरि सः प्रत्ययः कर्ता एव अर्थः गन्तव्यम् इति उच्यते गन्तव्यं तव्यत् प्रत्ययः तव्यत् प्रत्ययस्य कश्चन अर्थः वर्तते कः अर्थः कर्मार्थः ज्ञायते कर्मार्थः तद्वत् प्रकृतेपि किं जातं कश्चन प्रत्ययः क इति क प्रत्ययस्य कः अर्थः स्वार्थः कोऽपि अर्थः नास्ति कोऽपि अर्थः नास्ति इत्युक्ते स्वार्थः इत्यर्थः स्वार्थः इत्यस्य प्रत्ययः यस्मात् प्रातिपदिकात् क्रियते तस्य प्रातिपदिकस्य यः अर्थः स एव अर्थः प्रत्ययस्य यदि भवति तदानीम् अयं स्वार्थः इति व्यवहारः तदेव स प्रकृत्यर्थ एव प्रयोजनम् इदानीं रूपं लोके वर्तते तादृशं रूपं साधनीयमस्ति नास्ति इदानीं दाक्षिणात्या इति जातं रूपं वर्तते दाक्षिणात्तिका इति तद्रूपं साधनीयं स्वार्थे क प्रत्ययः दाक्षिणात्य दाक्षिणात्या ताप् दाक्षिणात्या क केणः इति एकं सूत्रम् अधीतमस्माभिः बहुव्रीहि समासः के परे अणोरस्व स्यात् दाक्षिणात्या क क अस्ति खलु प्रत्ययः के परे अणः रस्व स्यात् दाक्षिणात्या इत्यत्र अण् अस्ति खलु आकारः तस्य रस्वः किं जातं दाक्षिणात्यक इदानीं किम् इदानीम् अजात्यतष्टाप् इत्यनेन टाप् पुनः दाक्षिणात्यका इति जातम् पूर्वं किं दक्षिणा तस्मात् दाक्षिणात्य तस्मात् टाप् दाक्षिणात्या तस्मात् स्वार्थे का दाक्षिणात्या का केणः रस्वः दाक्षिणात्या का तस्मात् पुनः टाप् दाक्षिणात्यक आ इति अस्ति इदानीम् उदीच प्रत्ययस्थात् पूर्वस्यात् इदाप्यसुपः प्रत्ययस्थः अस्ति प्रत्ययः अस्ति ककारः प्रत्ययस्थात् ककारात् पूर्वस्य अकारस्य इकारः स्यात् आपि परे स आप सुपः परो न चेत् सुपः परः नास्ति खलु नास्ति चेत् नित्यमित्वं प्राप्तम् इत्वे प्राप्ते उदीचामातस्थाने एकपूर्वायाः इति अग्रे एकं सूत्रं वयं पठामः अचिरादस्ति उदीचामातस्थाने एकपूर्वायाः नाम ककारपूर्वं ककारात् पूर्वं यत्र टाप् आसीत् तत्र टापः ह्रस्वः कृतश्चेत् तस्य अकारस्य इत्वं विकल्पेन भवति इति तस्य सूत्रस्य अर्थः दाक्षिणात्याक इत्यवस्थायां केणः इति ह्रस्वः कृतः खलु टाप् टापः ह्रस्वः कृतः तस्य अकारस्य विकल्पेन इदानीम् इत्वं प्राप्नोति विकल्पेन प्रत्ययस्थात् इत्यनेन नित्यं प्राप्तं बाधित्वा उदीचामातस्थान इत्यनेन विकल्पेन प्राप्तं विकल्पेन प्राप्ते तदपवादतया इदं वार्तिकम् आरब्धं यदि तत्र त्यक् प्रत्ययः अस्ति तर्हि त्यक् इति यकारोत्तरवर्ति अकारस्य विकल्पेन इत्वं न भवति किन्तु नित्यमेव त्यक् त्यपोश्च दाक्षिणात्यिका ज्ञायते दाक्षिणात्यिका इहत्यिका इह इति अव्ययम् इह नाम अत्र इत्यर्थः अस्मिन् इह इति अव्ययात् अव्ययात्यप् इति इह भव इदानीं भवत्यः इहत्याः इहत्तिकाः अवगतम् अत्र भवन्ति खलु इह भव अव्ययात्यप् इति एकं सूत्रमस्ति त्यप् त्या इति अवशिष्यते हलन्त्यम् इहत्या तद्धितान्तः अयं स्त्रीत्वविवक्षायां टाप् इहत्या
इदानीं स्वार्थे क प्रत्ययः इहत्या क केणः इति ह्रस्वः इहत्यक इदानीं पुनः स्त्रीत्वविवक्षायां पुनः ट इहत्यक आ खलु प्रत्यय प्रत्ययस्थादित्यनेन नित्यमित्वं प्राप्तम् नित्ये इत्वे प्राप्ते उदीचानातस्थाने एकपूर्वायाः ककारः पूर्वे परे अस्ति खलु ककारात् पूर्वं यत्र टाप् आसीत् ह्रस्वः कृतः तस्य ह्रस्वस्य अकारस्य इकारः विकल्पेन विधीयते तेन सूत्रेण अवगम्यते अतः विकल्पेन इत्वे प्राप्ते तदपवादतया त्यक्त्यपोश्च त्यक् प्रत्ययविषये तु नित्यमित्वम् त्यक् पूर्वं दृष्टं दाक्षिणात्यका इति त्यप् इदानीं दृश्यमानमस्ति उदाहरणम् इहत्येका जातम् इहत्येका अग्रे न यासयोः इति सूत्रं न यासयोः निषेधार्थकम् अव्ययम् याच अथवा याश्च साश्च यासौ तयोः यासयोः नाम यत्तदोः इत्यर्थः अवगतं यत्तदोः यत् शब्द तच्छब्दयोः विषये प्रत्ययस्थात् इति त्वं न भवति न यासयोः अवगतं प्रत्ययस्थात् कात् पूर्वस्य इत् आपि असुपः सर्वमनुवर्तते इदानीं यका इति एकं रूपमस्ति यका सका इति रूपं साधनीयं कथं यका यत् ह्यः अस्माभिः सर्विका इति रूपं दृष्टमासीत् सर्विका तद्वदेव यका यत् इति शब्दः एतत् सर्वनामसंज्ञकः खलु शब्दः सर्वविश्व उभौ उभयडत्रडतमान्यन्यतरित्रत्वत्वानेम समासिम पूर्वपरावृदक्षिणोत्तरापराधरणी व्यवस्थायां संज्ञायां समन्यातिनाख्यायाम् अन्तरं बहिर्योगोपनसंज्ञानयोः तद् तद् यद् एतत् इदम् अदस् एकद्वि युष्मदस्मद् भवतु किम् एवं शब्दाः सन्ति तत्र यत् तत् इति वर्तते भवतु यत् सर्वनाम संज्ञकः शब्दः अतः टेः प्राक् अकच् भवति अत्र टी यत् इत्यत्र अत् इति टी भागः वर्तते अतः यु अत् इति एतयोः मध्ये अक् इति आदेशः यु अक् अत् यकत् अवगतं यकत् स्त्रीत्वविवक्षायां टाप् सु इदानीम् असर्वनाम किं न अत्वम् इति वक्तव्यं त्यदादीनां यशामकारोन्तादेशः स्यात् विभक्तौ परतः यक अ सु अतो गुणे यक सु इदानीं स्त्रीत्वविवक्षायां टापि यक आ सु श्रवणदीर्घः यक सु हल्ङ्याभ्यो दीर्घः सुतस्य वृत्तं हल् इति हल् सुलोपः ज्ञायते यत् इति प्रातिपदिकं यत् इति सर्वनामसंज्ञकः शब्दः अतः अव्ययसर्वनाम्नाम् अकच् प्राक् टेः इति सूत्रेण टेः प्रागकच् यत् इत्यत्र अत् इति ति अतः ततः प्राक् अक् य अक् अत् यकत् इति जातम् त्यदादीनाम् अह सुप्रत्ययः वक्तव्यः त्यदादीनाम् अह अतो गुणे यक इति जातम् स्त्रीत्वविवक्षायां टाप् यक आ इदानीं पश्यतु प्रत्ययस्थात् प्रत्यय अकच् प्रत्ययः खलु प्रत्ययस्थात् ककारात् पूर्वस्य अकारस्य इकारः स्यात् यकारोत्तरवर्ती अकारस्य इकारः स्यात् आपि परे अस्ति खलु आपि साप् सुपः परो न चेत् सुपः परे नास्ति
अतः इत्थं प्राप्तं प्रत्ययस्थादित्यनेन न यासयोः यत्तदोः इत्थं न स्यात् यत् इति शब्दः खलु अतः यका एवमेव सका हाँ? या इत्यस्य कः अर्थः स एव अर्थः अवगतं या इत्यस्य यः अर्थः स एव अर्थः शब्दसौष्ठवाय तादृशप्रयोगः क्रियते तावदेव किञ्चित् मम पुरतः मम पुरतः यः अस्ति सः सुलभतया नावगच्छेत् इति कृत्वा यका आगच्छतु इति कथयति अथवा सका आगच्छतु सखा न सका आगच्छतु इत्युक्ते सा आगच्छतु यकः आगच्छतु सकः आगच्छतु भवकान् आगच्छतु भवकान् भवान् इत्यस्य यः अर्थः स एव अर्थः भवकान् एवमेव कुत्र पचतकि इत्यपि भवति पचतकि पचति देवदत्तः पचति देवदत्तः पचतकि अवगतं पचतकि पचतकः पचतकन्ति ज्ञायते भवतु विचारः तद्धिते अस्ति तत्र पश्यामः यदि तावत् दूरं गच्छामः हाँ किं जातमग्रे सका तत् सु अव्ययसवो नाम्ना मकच् प्राक्टेः तत् तत् सु तु अक् अत् तकत् तकत् तत् खलु तकत् तकत् सु इदानीं त्यदादिनामः अतो गुणे तक सु स्त्रीत्वे टापि तक आ सु अस्ति खलु अत्रापि तत् प्रत्ययस्थः ककारः आपरे अस्ति अतः तकारोत्तरवर्त्यकारस्य इकारः प्राप्नोति प्राप्ते न यासयोः इति निषेधः अल्ङ्यादिना सुलोपः तदोस्सस्सावनन्त्ययोः इति एकं सूत्रमस्ति तदोः नाम तकार त्यदादीनां तकारदकारयोः सह स्यात् तदोः सह सौ सुपरे अस्ति खलु सुपरगत्वं तक आसु इति आसीत् त्यदादीनाम् अथवा एतत्तदोः तकारस्य तदोः सह स्यात् सौपरे तदोस्सस्सावनन्त्ययोः अनन्त्ययोः तकारदकारयोः अनन्त्य अन्त्ये नास्ति खलु तकारः अन्त्ये नास्ति आदौ अस्ति अनन्त्ययोः तकारदकारयोः त्यदादीनां सकारः आदेशः भवति सौपरे सुपरे अस्ति खलु तक आसु तकासु त्यदादिषु अस्ति खलु तकत् इति शब्दः अतः तकारस्य सकारः सका अवगतं नावगतं सुलोपः तदनन्तरं कर्तव्यः यदि आदौ क्रियते प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन आनेतुं शक्यते प्रत्ययलोपे प्रत्ययलक्षणम् आनीय वक्तुं शक्यते ज्ञायते अग्रे अत्र स्थगयामः मुनित्रयं नमस्कृत्य तदुक्तेः परिभावे च वैयाकरणसिद्धान्तकौमुदीं विरच्यते।